आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर दिवाकर नमस्तुभ्यं प्रभाकर नमोस्तुते। एहि सूर्यसहस्रांशो तेजोरासे जगत्पते अनुकंपय मां प्रीत्या गृहाणार्घ्यं दिवाकर। नमः सवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिल्चि नारायण शंकरात्मने। तेजसामसि तेजस्वी त्रयीमूर्ति दिवाकरः पद्मबन्धुः सह प्रांशुः आदित्यः शरणं मम। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं च अग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवदैच्छः समागम्य दृष्टुमभ्यागतो रणम् उपागम्य ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसि। आदित्य हृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गवस्थिः एष ब्रह्मश्च विष्णश्च शिवः स्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपाम्पतिः पितरो वसवः साध्या यस्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पुषागवस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टा मार्ताण्डपुंसुमान् हिरण्यगर्भः शिशिरः